प्रणम्य शिरसा देवं गौरी पुत्रं विनायकं भक्ता वासं स्मरे निच्छमायुष्कामार्थ सिद्धये प्रथमं वक्रतुंडं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिंगाश्वं गजवक्त्रं चतुर्धकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं बालचंद्रं च दशमं तु विनायकं एकदशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्याधीन लभते विद्यां धनाधीन लभते धनं पुत्रार्थे लभते पुत्रान्मोक्षार्थे लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्ध्यं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति संकटनाशनम नाम गणेशद्वादश नाम स्तोत्रम संपूर्णम्।